कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते नवमस्कन्धे अथ षष्ठोऽध्यायः। श्रीशुक उवाच विरूपकेतुमाशम्भुरम्बरीषसुतास्त्रयः विरूपात् प्रसदश्वोऽभूत् तत्पुत्रस्तु रथितरः। रथितरस्या प्रजस्य भार्यायां तन्तवेर्थितः अंग्यराजनयामास ब्रह्मवर्चस्विनः सुतान्। एते क्षेत्रे प्रसूता वै पुनस्त्वाङ्गीरसा स्मृताः रथितराणां प्रवराः क्षत्रोपेता द्विजातयः। क्षुवतस्तु मनोर्यज्ञे इक्ष्वाकुर्घ्राणतश्रुतः तस्य पुत्र सतज्येष्ठा विकुक्षी निमिडण्डकाः। तेषां पुरस्तादभवन् नार्यावर्ते नृपानृप पञ्चविंशतिपञ्चाश्च त्रयो मध्ये परिण्यतः। स एकदाष्टकाश्राद्धे इक्ष्वाकुसुतमादिशत् मांसमानीयतां मेध्यं विकुक्षे गच्छमाचिरं। तथेति स वनं गत्वा मृगान् हत्वा क्रियार्हणान् शान्तो बुभुक्षितो वीरः शशं चाददपस्मृतिः। शेषं निवेदयामास पित्रे तेन च तद्गुरुः नोदितः प्रोक्षणायाः दुष्टमेतदकर्मकं। ज्ञात्वा पुत्रस्य तत्कर्म गुरुणा विहितं नृपः देशान्निस्सारयामास सुतं त्यक्तविधिं वृषा। स तु विप्रेण संवादं जापकेन समाचरन् त्यक्त्वा कलेवरं योगी शौतेनावापयत्परं। पितुर्परते भेत्य विकुक्षी पृथिवीमिमां सासदीजे हरिं यज्ञैः शशाद इति विश्रुतः। पुरञ्जयस्तस्य सुत इन्द्रवाह इति दितः कुकस्थ इति चाप्युक्तः शृणु नामानि कर्मभिः। कृतान्त आसीत् समरो देवानां सह दानवैः पार्ष्णिर्गाहो व्रतो वीरो देवैर्दैत्यपराजितैः। वचनाद्देवदेवस्य विष्णोर्विश्वात्मनः प्रभो वाहनत्वे वृतस्तस्य बभूवेन्द्रो महावृषः। स सन्नद्धो धनुर्दिव्यम् आदाय विशिकांश्रितान् स्तूयमान समारुह्य युयुत्सु ककुदिस्थितः। तेजसाप्यायितो विष्णो पुरुषस्य परात्मनः प्रतीच्यां दिशि दैत्यानां न्यरुणत्रिदशैपुरं। तैस्तस्य चाभूत्प्रधनं तुमुलं लोमहर्षणं यमाय भल्लैरनयत् दैत्यान्येभिर्ययुर्मृधे। तस्येषु पाताभिमुखं युगान्ताग्निमिवोल्बणं विसृज्य दुद्रुवुर्दैत्या हन्यमाना स्वमालयं। जित्वा पुरं धनं सर्वं सश्रीकं व्रजपाणये प्रत्ययच्छत् स राजर्षिरिति नामभिराहृतः। पुरञ्जयस्य पुत्रोऽभूत् अनेनास्तत्सुतः प्रथु विश्वरन्दिस्ततश्चन्द्रो युवनाश्वस्य तत्सुतः। सावस्तस्तत्सुतो येन सावस्ती निर्ममे पुरी बृहदस्वस्तु सावस्तिस्ततः कुवलयाश्वकः। यप्रियार्थमुतङ्कस्य धुन्धुनामासुरं बली सुतानामेकविंशत्या सहस्रैरहनद्व्रतः। धुन्धुमार इति ख्यातस्तत्सुतास्ते च जज्ज्वलुः धुन्धोर्मुखाग्निना सर्वे त्रय एवावशेषिताः। दृढाश्वकपिलाश्वस्य भद्राश्व इति भारत दृढाश्वपुत्रो हर्यश्वो निकुम्भस्तत्सुतः स्मृतः। वरहणाश्वो निकुम्भस्य कृशाश्वोऽथास्य सेनजित् युवनाश्वो भवत्तस्य सोनपत्यो वनं गतः। भार्या सतेन निर्विण्ण ऋषयोश्च कृपालवः इष्टिं स्म वर्तयांश्चक्रुरिन्द्रिं तेषु समाहिताः। राजा तद्यज्ञसदनं प्रविष्टो निशितर्षितः दृष्ट्वा शयानान् विप्रासान् पपौ मन्त्रजलं स्वयं।
उत्थितास्ते निशाम्याथ व्युदकं कलशं प्रभो प्रपच्छुकस्य कर्मेदं पीतं पुंसवनं जलं राज्ञा पीतं विदित्वाथ ईश्वर प्रतिहेनते ईश्वराय नमश्चक्रुर् अहो दैव वलं वलं ततः काल उपावृत्ते कुक्षिं निर्विद्य दक्षिणं युवनाश्वस्य तनयश्चक्रवर्ती जजानः कं धास्यति कुमारोऽयं स्तन्यं रोरूयते भृशं मां धाता वत्समारोदे ऋतीन्द्रो देशनीमदात् न ममार्पिता तस्य विप्रदेव प्रसादतः युवनाश्वोऽथ तत्रैव तपसा सिद्धिमन्वगात् त्रषदस्योरितीन्द्रोऽङ्गः विददे नाम तस्य वै यस्मात्र सन्ति उद्विग्ना दस्यवो रावणादयः यौवनाश्वोतमान् धाता चक्रवर्तवनिं प्रभुः सप्तदीपवतीमेकः शशासाच्युत तेजसा ईजे च यज्ञं क्रतुभिरात्मविद्भूरि दक्षिणैः सर्वदेवमयं देवं सर्वात्मकमतीन्द्रियं द्रव्यं मन्त्रो विधिर्यज्ञो यजमानस्तथत्विजः धर्मो देशस्य कालस्य सर्वमेतद्यदात्मकं यावत् सूर्य उदेति स्म यावच्च प्रतितिष्ठति सर्वं तद्यौवनाश्वस्य मान्धातु क्षेत्रमुच्यते शशविन्दोर्दुहितरि विन्दुमत्यामधान्नृपः पुरुकुत्सम्बरीशं मुचुकुन्दं च योगिनं तेषां स्वसार 50 सौभरिं विव्ररे पतिं यमुनान्तर्जले मग्नस्तप्यमानः परन्तपः निर्वृत्तिं मीनराजस्य वीक्ष्य मैथुनधर्मिणः जातस्पृहो नृपं विप्रः कन्यामेकामयाचत सोऽप्याह गृह्यतां ब्रह्मन् कामं कन्या स्वयंवरे स विचिन्त्या प्रियं स्त्रीणां जरठोऽयमसम्मतः वलीपलित एजत्क इत्यहं प्रत्युदाहृतः साधयिष्ये तथात्मानं सुरश्रीणाम् अवीप्सितं किं पुनर्मनुजेन्द्राणाम् इति व्यवसितप्रभुः मुनिप्रवेशितक्षत्रा कन्यान्तपुरमृद्धिमत् वृतस्य राजकन्याभिरेकपञ्चाशतावरः तासां कलिरभूद्भूयास् तदर्थे पोय्यसौहृदं ममानुरूपो नायं व इति तद्गतचेतसां सवौववृच्चास्ताभिरपारणीय तपस्यानर्घपरेच्छदेषु ग्रहेषु नानोपवनामलाम्भ सरस्सु सौगन्धिककाननेषु महार्हशय्यासनवस्त्रभूषण स्नानानुलेपाभ्यवहारमाल्यकैः स्वलङ्कृतस्त्रीपुरुषेषु नित्यदा रेमेनुगायद्विजभृङ्गवन्दिषु यद्ग्राहस्थं तु संवीक्ष्य सप्तदीपवतीपतिः विस्मितस्तम्भमहजात् सार्वभौमश्रियान्वितम् एवं गृहेष्वभिरतो विषयान् विविधैः सुखैः सेवमानो न चातुष्यत् दाज्यस्तोकेरिवानलः स कदाचित् उपासीन आत्मा प्रभुवन आत्मनः ददर्श बहुवचाचार्यो मीनसङ्गसमुत्थितम् अहो इमं पश्यत मे विनाशं तपस्विन सच्चरितव्रतस्य अन्तर्जले वारिचरप्रसङ्गात् प्रच्यावितं ब्रह्मचिरं धृतं यत् सङ्गं त्यजेत मिथुनव्रतिनां मुमुक्षुः सर्वात्मनान् सृजेद्बहिरिन्द्रियाणि एकश्चरन् रहसि चेत्तमनन्त ईशे युञ्जीत तद्व्रतिषु साधुषु चेत्प्रसङ्गः एकस्तपस्वविहमथाम्भसि मत्स्यसङ्गात् पञ्चाशदाशमुत 5सहस्रसर्गः नान्तं व्रजाम्युभयकृत्यमनोरथानां मायागुणैर्हतमतिर्विषयेऽर्थभावः एवं वसन्गृहे कालं विरक्तो न्यासमास्थितः वनं जगामानुययुस्तत्पत्न्यपतिदेवताः तत्र तप्त्वा तपस्तीक्ष्णम् आत्मकर्षण आत्मवान् सहैवाग्नेभिरात्मानं युयोज परमात्मनि तास्वप्रत्युर्महाराज निरीक्षाध्यात्मकीं गतिम् अन्वीयुस्तत्प्रभावेण अग्निं शान्तमिवार्चिषः। जय जय स्वस्ति। श्रीमद्भागवते महापुराणे
पारमहंस्यासहितायां नवमस्कन्धे सौभर्याख्याने षष्ठोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो नमः।